अथ नवमः सर्गः। ततो निकुम्भो रभसः सूर्यशत्रुर्महाबलः सुप्तघ्नो यज्ञकोपश्च महापार्श्वमहोदरौ अग्निकेतुश्च दुर्धर्षो रश्मिकेतुश्च राक्षसः इन्द्रजिच्च महातेजा बलवान् रावणात्मजः प्रहस्तोऽथ विरूपाक्षो वज्रदंष्ट्रो महाबलः धूम्राक्षश्चातिकायश्च दुर्मुखश्चैव राक्षसः परिघान् पट्टिशान् प्रासान् शक्तिपरश्वधान् चापानि च सुबाणानि खड्गांश्च विपुलाम्बुभान् प्रगृह्य परमक्रुद्धाः समुत्पत्य च राक्षसाः अब्रुवन् रावणम् सर्वे प्रदीप्ता इव तेजसा। अद्य रामम् वधिष्यामः सुग्रीवम् च सलक्ष्मणम् कृपणम् च हनूमन्तम् लङ्कायेन प्रधर्षिता। तान् गृहीतायुधान् सर्वान् वारयित्वा विभीषणः अब्रवीत् प्राञ्जलिर्वाक्यम् पुनः प्रत्युपवेश्यतान्। अप्युपायैस्त्रिभिस्तातयोऽर्थः प्राप्तुम् न शक्यते तस्य विक्रमकालांस्तान् युक्तानाहुर्मनीषिणः प्रमत्तेष्वभियुक्तेषु दैवेन प्रहतेषु च विक्रमास्तात सिद्ध्यन्ति परीक्ष्य विधिना कृताः। अप्रमत्तम् कथम् तम् तु विजिगीषुम् बले स्थितम् जितरोषम् दुराधर्षम् तम् धर्षयितुमिच्छथ समुद्रम् लङ्घयित्वा तु घोरम् नदनदीपतिम् गतिम् हनूमतो लोके को विद्यात्तर्कयेत वा। बलान्यपरिमेयानि वीर्याणि च निशाचराः परेषाम् सहसावज्ञा न कर्तव्या कथञ्चन। किम् च राक्षसराजस्य रामेणापकृतम् पुरा आजहारजनस्थानाद्यस्य भार्याम् यशस्विनः खरो यद्यति वृत्तस्तु स रामेण हतो रणे अवश्यम् प्राणिनाम् प्राणा रक्षितव्या यथा बलम्। एतन्निमित्तम् वैदेही भयम् नः सुमहद्भवेत् आहृता सा परित्याज्या कलहार्थे कृतेनु किम् न तु क्षमम् वीर्यवता तेन धर्मानुवर्तिना वैरम् निरर्थकम् कर्तुम् दीयतामस्य मैथिली। यावन्न स गजाम् साश्वाम् बहुरत्नसमाकुलाम् पुरीम् दारयते बाणैर्दीयतामस्य मैथिली। यावत् सुघोरा महती दुर्धर्षा हरिवाहिनी नावस्कन्दति नो लङ्काम् तावत् सीता प्रदीयताम्। विनश्येद्धि पुरी लङ्का शूराः सर्वे च राक्षसाः रामस्य दयिता पत्नी न स्वयम् यदि दीयते प्रसादये त्वाम् बन्धुत्वात् कुरुष्व वचनम् मम हितम् तथ्यम् त्वहम् ब्रूमि दीयतामस्य मैथिली। पुरा शरत्सूर्यमरीचि सन्निभान्नवाग्रपुङ्खान् सुदृढान् नृपात्मजः सृजत्यमोघान् विशिखान् वधायते प्रदीयताम् दाशरथाय मैथिली। त्यजाशु कोपम् सुखधर्मनाशनम् भजस्व धर्मम् रतिकीर्तिवर्धनम् प्रसीद जीवेम सपुत्रबान्धवाः प्रदीयताम् दाशरथाय मैथिली। विभीषणवचः श्रुत्वा रावणो राक्षसेश्वरः विसर्जयित्वा तान् सर्वान् प्रविवेश स्वकम् गृहम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे नवमः सर्गः।